ஸ்ரீ குருபியூனமக அனைவருக்கும் நமஸ்காரம் இன்று ஸ்ரீ ராமபிரான் அவதரித்த நவமி திதி மற்றும் திருவோண நட்சத்திரம் கூடிய நாள் அடுத்து ஸ்ரீராம நவமி வர உள்ளது நாம் மிகவும் சக்தி வாய்ந்த ஆதிசங்கரர் இயற்றிய ஸ்ரீராம புஜங்க பிரயாத்த ஸ்தோத்திரம் பாராயணம் செய்யலாம் உண்மையில் இந்த ஸ்தோத்திரம் வேதத்தின் சாரமாக திகழ்கிறது யார் ஒருவர் ராமபிரானை வணங்கி வேதத்தின் சாரமாக விளங்கும் இந்த ஸ்ரீ புஜங்க பிரயாத்த ஸ்தோத்திரத்தை தினமும் நம்பிக்கையுடன் பக்தியுடன் சொல்கிறார் அவர்களது வாழ்வில் உள்ள துன்பங்கள் பாபங்கள் அனைத்தும் அழியும் அவர்களுக்கு ராமனின் பேரொளால் மகிழ்ச்சியான வாழ்வு கிடைத்திடும் இறுதியில் அவனை ஸ்ரீராமனாகி விடுகிறான் அவனே புண்ணியசாலியாகவும் ஆவான் அப்படின்னு இந்த ஸ்தோத்திரத்தோட பல ஸ்ருதி சொல்றது நம்ம ஸ்தோத்திரத்தை பார்க்கலாம் ஸ்ரீராம புஜங்க பிரயாத்த ஸ்தோத்ரம் விசுத்தம் பரம் சச்சிதானந்த भान्तं गुहान्तं गुणान्तं सुकान्तं स्वयं दाम रामम् प्रपद्ये शिवं नित्यमेकं विभुं तारकाक्यं सुखाकारमाकार शून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महेशम् प्रपद्ये यदा वर्णयत्कर्णमूलेन्तकाले शिवो राम रामेति रामेति काश्याम् परं परम् ब्रह्मरूपं भजेहं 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 भजेहम् महारत्नपीठे शुभे कल्पमूले सुकासीनमादित्यकोटिप्रकाशम् सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेहं भजेहं क्वणरत्नमञ्जीरपादारविन्दं लसन्मे कलाचारुपीताम्बराढ्यम् महारत्

पुरः प्राञ्जलीनाञ्जनीयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तम् भजेहं भजेहं सदा रामचन्द्रं त्वदन्यं न मन्ये न मन्ये न मन्ये यदा मत्समीपं कृतान्तस्समेत्य प्रचण्ड प्रकोपैर्भटैर्भिषयेन्मा तदा विष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणाशं सखोदण्डबाणम् निजे मानसे मन्दिरे सन्निदेहि प्रसीद प्रसीद प्रभो रामचन्द्र ससौमित्रिणा कैकयीनन्दनेन कै स्वशक्त्यानुभक्त्या च संसेव्यमान स्वभक् ग्रगण्यैः कपिशैर्मखीशैः अनेकैरनेकैश्च राम प्रसीद नमस्ते नमोऽस्ति च राम प्रसीद प्रसादि, प्रसादि प्रसादि प्रकाशं प्रभो मां त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत्त्वधन्यं न मन्ये यतो बोधमेयं वियद्वायुतेजो जलोर्व्याधिकार्यं चरं चाचरञ्च नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यम् नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलव्याय तुव्यम् नमो वेद वेद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते समस्तप्रपञ्च प्रभोगप्रयोगप्रमाणप्रवीण मदीयं मनस्त्वत्पदद्वन्द्वसेवं विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यै शिलापि त्वदङिक्षमासङ्गिरेणुप्रसादादि चैतन्यमादत्त राम नरस्त्वत्पदद्वन्द्वसेवा विदानात् सुचैतन्यमेतीति किंचित्रमत्र पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन्त्यन्वहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते तन्न पश्यन्त्यतोन्ते सपुण्यसगण्यः शरण्यो ममायं नरो वेदयो देव चूडामणिं त्वाम् सदाकारमेकं चिदानन्दरूपम् मनोवागगम्यम् परन्दाम राम प्रचण्डप्रतापप्रभावाभिभूत प्रभूतारिवीरप्रभो रामचन्द्र बलं ते कथं वर्ण्यतेतीव बाल्ये यतो कण्डिचण्डीशको दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्गमध्यस्तरक्षो गणेशम् भवन्तं विना रामवीरो नरो वा सुरो वामरो वा सदा राम रामेति रामामृतम् ते सदा राममानन्द निष्यन्द कन्दम् पिबन्तं नमन्तम् सुदन्तम् हसन्तम् हनुमन्तमन्तर्भजेतम् नितान्तम् सदा राम रामेति रामामृतं ते सदा राममानन्द निष्यन्द कन्दम् पिबन्नन्वहम् नन्वहम् नैव मृत्योः विबेमि प्रसादादसादा तवैव असीतासमेतैरकोदण्डभूषैः असौमित्रिवन्द्यैरचण्डप्रतापैः अलङ्केशकालैरसुग्रीवमित्रैः अरामाभिधेयैरलं दैवतैर्नः अवीरासनस्तैरचिन्मुद्रिकाड्यैः अभक्ताञ्जनेयादितत्त्वप्रकाशैः अमन्दारमूलैरमन्दारमालैः अरामाभिधेयैरलं दैवतैर्नः असिन्धुप्रकोपैरवन्द्यप्रतापैः अबन्धुप्रयाणैरमन्दस्मिताढ्यैः अदण्डप्रवासैरकण्डप्रबोधैः अरामाभिधेयैरलं दैवतैर्नः हरे रामसीतापते रावणारि करारे मुरारे सुरारे परेति लपन्तं नयन्तं सदा कालमेवं समालोकयालोकया शेषबन्धो नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकयी कै नन्दनेड्य नमस्ते सदा वानराधीशवन्द्य नमस्ते नमस्ते सदा रामचन्द्र प्रसीद प्रसीद प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डरिकाल प्रसीद प्रसीद प्रपन्नानुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र भुजङ्गप्रयातं परं वेदसारं मुदा रामचन्द्रस्य भक्त्या च नित्यम् पठन् सन् चिन्तयन् स्वान्तरङ्गे स एव स्वयं राम चन्द्र सदन्यः स एव स्वयं रामचन्द्र सदन्यः स एव स्वयं रामचन्द्र सदन्यः इति श्रीमच्चङ्कराचार्यकृतं श्रीरामभुजङ्गप्रयातस्तोत्रं सम्पूर्णं श्रीगुरुभ्यो नमः हरिः ओम्